పార్వతీపతయే హర హర మహాదేవ. అందరు నమస్కారం చేసుకోండి. ఓం శ్రీ గురుభ్యో నమః. శ్రీ మహాగణాధిపతయే నమః. ఓం దేవీం వాచమయం దేవాస్తాం విశ్వరూపా పశవో వదంతి సా నో మంద్రేషమార్జం దహనాధేనువాహస్మానవదుష్టదైతయం ముహూర్తముహూర్తస్తు యశివానామరూపాభ్యాం దేవే సర్వమంగళాతయో సమత్మనాత్మం ధాం నరవతో జయమంగళం. శుక్లాం వరందేవం దశవర్ణం చతుర్భయం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. తదేవ లగ్నం శతనం దేవతారాబలం చంద్రబలం దేవా విద్యాబలం దైవబలం తదేవ గౌరీపదేఘ్నేం స్మరామి. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధిహరణ్యే త్ర్యంబకే దేవే నారాయణ నమోస్తుతే. విఘ్నేశవితమార్తాళ చంద్రేంద్రోపేంద్రమంధానమో గణపతే దిభ్యం బ్రహ్మాణం బ్రహ్మణస్పతే నిహారశైలరాజేంద్రయానందోద్భవగాణ విఘ్నాంధకారమార్తాణ విఘ్నరాజ నమామ్యహం. శ్రీ మహాగణాధిపతే నమః. శ్రీ ఉమామహేశ్వరాభ్యా నమః. శ్రీ లక్ష్మీనారాయణాభ్యా నమః. శ్రీ వాణీహిరణ్యగర్భాభ్యా నమః. శ్రీ నమః. శ్రీ అరుంధతిష్టాభ్యా నమః. వాచపతేభ్యో నమః. శ్రీ గురుచరణారవిందాభ్యా నమః. సర్వేభ్యో బ్రాహ్మణేభ్యో మహాజనేభ్యో నమః. ఆచమ్య ప్రాణాయమ్య ఓం శంభవే స్వాహ. ఓం శంకరాయ స్వాహ. ఓం శాంతాయ స్వాహ. ఓం శాశ్వతాయ నమః. ఓం శివాయ నమః. ఓం స్థాణవే నమః. ఓం భవానీపతే నమః. ఓం భూతిధార నమః. ఓం త్రిపురాంధకార నమః. ఓం త్రినయనా నమః. ఓం శ్రీకంఠాయ నమః. ఓం కాలాంధకార నమః. ఓం శర్వాయ నమః. ఓం ఉగ్రాయ నమః. ఓం భవాయ నమః. ఓం భర్గాయ నమః. ఓం భీమా నమః. ఓం జగదానాథాయ నమః. అక్షయాయ నమః. మహేశ్వరాయ నమః. ఈశ్వరాయ నమః. మహాదేవాయ నమః. ఓం తిష్టంత భూతమాచాహేతే భూం భారకాహేతే శామైర్వేదేన బ్రహ్మసమారభే. ఓం భోః ఓం భువః గుందవః ఓం మహా ఓం జనః ఓం దవః గుందత్యమం దత్సవితర్వరేణం భర్గో దేవశమిధియానం ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మభోర్భవస్సవరో మమ అనుకోండి అందరూ. యజమాన శోభార్థదుర్తక్షేద్వార శ్రీ పరమేశ్వర పరమేశ్వరవేత్యర్థం మహాజంబోరాజ్ఞా ప్రవర్తమానస్యాద్య బ్రహ్మణः ద్వితీయపరహరే ద్వితీయార్ధే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరాష్టాభిమహాయుగే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోः దక్షిణభాగే కృష్ణకావేర్యోర్మధ్యదేశే శ్రీశైలమహాక్షేత్రే కళ్యాణమండపంగా భ్రమరాంబాసమేతమల్లికార్జునస్వామి సన్నిధోऽస్మిన్ వర్ధమాన వ్యవహారి చాంద్రమాణ శ్రీక్రోధనామ సముద్రే దక్షాశరదో కార్తీకమాసే కృష్ణపక్షే షష్ట్యాం వాసరः సౌం బృహస్పతివాసరే సమనక్షత్రే శుభయోగే శుభకరణే వంగణవేష్టాయాం శోభతదౌ అస్య యజమానస్య. ఎందుకు శ్రీమాం త్రిమదః పైడిపల్లగోత్రోద్భవస్య పృథ్వీ దత్త రమ్య శృతి అన్విక తులసీనామ్య సౌర్యమానస్య నిర్మేళగోత్రోద్భవస్య అభిషేక్ సింగ్ శ్రీమల్లికానామ్య సహకుటుంబానాం అస్మాకం అనుకోండి అందరూ. సహకుటుంబానాం సపుత్రే భౌతిబాంధవనా సప్రవాణాం క్షేమస్థైర్య ధైర్య విద్యా భయాజ్ఞేశ్వర్యా ఉచ్యర్థం ధర్మార్థకామ్యమోక్షచతుర్విధ సూర్యాదీనానవానాం గ్రహాణామానుకూల్యతా పృచ్ఛతమస్య శ్రీమన్మహాదేవదేవేశ్వరస్య జగత్కుటుంబేజమేధస్య హరిబ్రహ్మేంద్ర నిఖిల సురాసురమకుటమణినికరగణ సంసేవితపాదాంగులస్య శ్రీశ్రీశైలక్షేత్రమాస్య గంగా భ్రమరాంబాసిపతమల్లికార్జునస్వామి దేవతాపంతి సంగా భ్రమరాంబాసిపతమల్లికార్జునస్వామి దేవతాప్రేత్యర్థం లీలాభక్తికళ్యాణ మహోత్సవాఖ్యకర్మాదౌ నిర్విఘ్నైర్పరిసమాప్యర్థం శ్రీ మహాగణాధిపతి కరిష్యే తదంగకలసారాధం కరిష్యే కలసంగంధపుష్పాక్షతైరభ్యశ్చ. ఓం ఈశానకలశాగ్రే పూర్వే తత్పురస్తా ఘోర దట్నేయం సద్యో జాతస్వచ్చమే పుత్రవామదేవశ మధ్యే చ పరమశివः అథో భాగ్యప్రాక్తిశోద్ధాదిగా సద్రో మంగళసాకారచుద్రో మంగళహచిదే మధ్యస్థ జలమాన్ రూపం నాక్షాశవాత్మకం తత్రస్థలముత్కృష్టం దర్వతేర్ధోత్తమోత్తమం యథారథం నాక్షాత్ సౌరమతిస్వాం. ఓం ఆపభవతి స్వాభూతాన్యాపభ్రాణాపశ్వాపోన్నమాపో మృతమాప సమ్రాడాప విరాడాప స్వరాడాప చందాగుష్యాపో జ్యోతిగుష్యాపజోక్షాప సత్యమాప సర్వాధివతాపవద్భవస్వరాభవ. గంగే చమనే కృష్ణే గోదావరి సరస్వతే నర్మదా సింధుకావ్రియో జలేస్మన్నధిం గురు. అయాంత గణపతి పూజార్థం ధృతక్షేకారకా కలశోదయేనం పూజా ద్రవ్యాణం ప్రోక్ష్య దేవం ఆత్మానాన్యం ప్రోక్ష్య. ఓం అస్నిధేపరత్మాజ్యేష్ఠ పరబ్రాహ్మణ వినోదే భోంజోక్పశ్చేమ సూర్యముచ్చరం దమనవతే మళయాన స్వస్తే అమృతవై ప్రాణామృతమాప ప్రాణానే విధాస్తార్భూయతే స్వామిం సర్వజగన్నాథయావద్భుజాం నారకం దావత్ మం ప్రీతిభావేనాభిమే స్మన్నసింగరు స్థిరోభావృతోభా సుముఖోభా సప్రసన్నా భవా మామికోభా స్థిరాసనం గురు. ఓం గణాన్త్వా గణపతిం భవామహే కవిం కవీనామస్రవస్తమాం. ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्तन्नोदभिस्वेदसादनं श्रीमहागणाधिपतये नमः। ध्यायामि आवाहयामि समर्पयामि पादयोपाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमने समर्पयामि स्नान ॐ भूष्टामिह भवस्तान उच्चेतसादनामहे ऋणाचक्षसे योऽवस्यवतमोर्धः वाजतेनः विशतेरोमादरः तस्मारङ्गमावयश्चक्षया जनः शुद्धोदकस्नानपायामि स्नानान्तरशुद्धाचमनीयं समर्पयामि अभिवस्त्रात्मधनान्तरदामसुगापोयमानाः अभिचन्द्रावर्तवेन हिरण्याभ्यस्वार्धनो देवसोम अभिवस्त्रार्थमक्षता समर्पयामि यज्ञोपवीतं रवं भवितं हृयाविर्यच्छाचं पुरस्तादो आयुष्यमघ्रियं पदपञ्चसर्पं यज्ञोपवीतं बलमस्ततेजः यज्ञोपवीतार्थमक्षता समर्पयामि गन्धद्वारान्दरादृशां चपुष्टाङ्करणे महेश्वरीं सर्वभूतानां तामिहो बह्वे श्रियां श्रीगन्धां धारयामि आयनते वराणि दूर्वारोन्दपुष्मे हृदाश्च पुण्डरीकासमुद्रस्य गृहाय मे अलङ्कनार्थमक्षतार्मपुष्पैः पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णिकाय नमः। लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराय नमः। ॐ गणाधिपाय नमः। ॐ धूमकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ बालन्द्राय नमः। ॐ गजाननाय नमः। वक्रतुण्डाय नमः। शूर्पणाय नमः। हिरम्बाय नमः। स्कन्दपूर्वयाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। श्रीमहागणाधिपतये नमः। नानाविधपरिमलपुष्पाणि समर्पयामि। धूपवनस्पति भवेर्दिवे नानागन्धे सदाग्रे सर्वदेवानां धूपोऽयं प्रतिगुह्यतां। धूपमाग्रापयामि दीपं दर्शयामि धूपदेवार्णं शुद्धाचमर्पयामि। ॐ भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धियो न प्रचोदयात् तन्द्वा सच्चेन परिषिञ्चामृतसमृतोऽवस्थानमसि महागणाधिपनमसरार्थं दाडिमे प्रबीजापुरनारिकेप्रदान्निवेदयामि। ॐ वरुणाय स्वाहा। ॐ अनाय स्वाहा। ॐ यनाय स्वाहा। ॐ उदाय स्वाहा। ॐ समनाय स्वाहा। मध्ये मध्ये समर्पयामि। तत्र बहुनमस्तः वृक्षायां पादौ वृक्षायां शुद्धा समर्पयामि। भोगे फलैः सकर्पूरेर्नागवल्लिहितलयतमुक्ता चूर्णमाकिन्ताम्बूलं प्रतिगुह्यतां ताम्बूलमर्पयामि। ताम्बूलचर्मान्दौ शुद्धा चमनिमर्पयामि। ॐ हिरण्यपात्रं मधो पूर्णं दाति मधव्योसानिदे कथा ब्रह्मणौ भरते कथयमानायस्तेजो दाति कर्पूराननीराजनं दर्शयामि। नीराजनान्दौ शुद्धा चमर्पयामि। नमः पार्वतीपतये हर हर महादेव। ॐ सुमुखश्च एकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विघ्नराजोणादिवः धूमघणाध्यटपालदोजानः वक्रतुण्डशूर्पणो हेर्मस्कन्दपूर्वजः षोडशिदानामानि प्रेयचुन्यादिभि विद्यारम्भे वाच प्रवेशेन कमेधः सङ्ग्रामे सर्वकार्यैर्विघ्नस्तश्च न जायते। महागणाधिपतिर्मः सुवर्णधिमन्तपुष्पाञ्जलिं समर्पयामि। वक्रतुण्डमहाकायकोटिसूर्यप्रभा निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वदा। आत्मप्रदक्षिणमस्कारान् समर्पयामि। यस्य स्मृतनमितव पूजाख्यादिषु न्यूनं सम्पूर्णां य सद्यो वन्दे गणाधिप मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं देवा प्रपूर्णं ददस्मे। अनया ध्यान आवाहनान् षोडशोपचारपूजा च वसनवेद्यात् भगवान् सर्वात्मकः महागणाधिपतिर्वेदा सुप्रसन्ना व्रतो भवतु। तरे शुभकर्मण्य विघ्नमस्तु। गणाधिपतिप्रसादयजमानस्य शिरसा गृह्णामि। शिरसा गृह्णातु। सहस्रब्रह्मदेवी शतमूला शताङ्कुरा सर्वगं हरति मे पापं दुर्वादिस्वप्नाशिनी गणाधिपत्यनुग्रहबलसिद्धिरस्तु। यज्ञेर्किं देवाः धर्माण प्रतिमान्यासन्नतेहनाकमहिमानस्य सन्त्यत्र पूर्वसाध्याः सन्ततिवाः गणपतिं यथास्थानं प्रवेशयामि। पूजाकाले पुनरागमनाय च पूर्वोक्तेष्टायां शोभतदौस्य देवसलीलाभक्तकल्याणमहोत्सवाख्ये कर्मादौ सगणान्मन्त्रान्वाचयिष्ये कङ्कणयज्ञोऽमितपूजां च करिष्ये। ॐ अनुहवं मरिहवं मरिवादं मरिक्षवं स्वप्नान्तरं तद्भ्यषद्भ्यो दिशाम्यहम् अनुहोतं मरिहोदकं निगुणेभ्यसा गुणं मृगस्य सुतपण्या तद्भ्यषद्भ्यो दिशाम्यहम् हरातेऽग्निरस्वहराद्दरसरस्वते निवाते त्वाभिर्स्वस्तिते एत्मनस्पते स्वस्ति मे एत्मनस्पते। नमस्य कृष्णते रुद्राय नमो रुद्राय च कृष्णते गोष्ठमसनमस्ते स्तवामायुं देः सुगासनदवज्जोरमस्ते स्तवामायुं देः उद्गाते वसगणे सामगाय ब्रह्मपुत्रव समरे हृदये स्वस्तिरसगणेस्तवृतनस्वना भव कल्याणमनमं प्रविश मल्लिकार्जुनस्वामिनः सिंहासनार्धन्वासना करिष्ये। ॐ हां आधारक्तेर्वा ॐ हां पार्थिवान्नकन्दाय नमः। ॐ हां नितत्वान्तराय नमः। ॐ हां अनन्तासराय नमः। ओम हा वृत्ताकाराय नमः। ओम हा आनंदाय नमः। ओम हा कौरसौरप्रभाय नमः। ओम हा पंचभक्ताय नमः। ओम हा सिंहासनाय नमः। या सर्वज्ञं पूज्य मल्लिकार्जुनस्वामिनः सिंहासनारूढं कृत्वा तत्र शैववर्धने कलशमस्थाप्य कलशमासाद्य इमं मे वणक्तितमापूर्य इमं मे वणस्थितयोः मध्यात्मह्यात्वामोश्राशिके शैव कलशनतमास्थापयां पूजयामि। वर्धने कलशं गौरीमास्थापयां पूजयामि। वर्धने कलशपादौ प्रक्षाल्य शैव कलशमाचम्य प्राणानायम्य यजमानस्य नैरते सहितं दावाप्यर्थं मूलप्रकृतौ भारते श्रमद्वयं पूर्वोक्तेवगुणमेषायां स्वभदतवस्य देवस्य लीलाभक्तकल्याणमहोत्सवाख्यकर्मादौ कङ्कणज्ञापितपूजाञ्च करिष्ये। ॐ तन्महेशात्मे वाग्विशुद्धाय तन्नः प्रचोदयात्। कङ्कणज्ञापिता सर्वेभिताभ्य नमः। ध्यायामि आवाहयामि समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनहोमोपचारस्नानम्। ॐ भूष्टामिह भुवस्तानुच्चेधातनामहेणां जुष्टसे यौवस्योदमोदस्य वाजेतेनः क्षतेरुभद्रा तस्मा अरङ्गमावयस्यक्षयाभ्यजन्मसापो जलदाचनः शुद्धोदकस्नापयामि स्नानान्तरं शुद्धाचमनीयं समर्पयामि अभिवस्त्रार्थमक्षतामर्पयामि यज्ञोपितार्थलग्नार्थक्षतात्मः पुष्पैः पूजयामि। ॐ शम्भवे नमः। ॐ शङ्कराय नमः। ॐ शान्ताय नमः। ॐ शाश्वताय नमः। शिवाय नमः। ॐ स्थाणुवे नमः। ॐ भवानीपते नमः। ॐ भूतिसार नमः। भ्रान्तकार नमः। महादेवाय नमः। नानाविधपरिमళपत्रपुष्पाणि समर्पयामि। धूपमाग्रापयामि देवं दर्शयामि धूपदेवार्णं शुद्धाचमोपयामि। ॐ भोर्भुवस्वः ॐ तत्सवितर्वरेण्यं भर्गो देवस्य देवायानं प्रचोदयात्। हृदं वा सच्चेन परिशिण्यामृतवसमृतोपस्तनमसि कङ्कणज्ञोपिता सर्वेभ्यो नमः। दाडिमेव कदलीफलान् निवेदयामि। ॐ वरुणाय स्वाहा। ॐ मनाय स्वाहा। ॐ यनाय स्वाहा। ॐ मनाय स्वाहा। ॐ समनाय स्वाहा। मध्ये मध्ये पाणिमुपयामि। तत्र बहुनमस्तौ वृक्षायां पादौ वृक्षायां श्रद्धा आचममुपयामि तां मुहुपयामि नैराजनम्। ॐ हिरण्यपात्रं मधो पूर्णं ददाति। मधव्योशनदेकथा ब्रह्मणो परदेकथैव यजमानायस्तेजो ददाति। कर्पूरानुनैराजनं दर्शयामि नैराजनान् शुद्धाचमनीयं समर्पयामि। नमः పార్వతీపదే హర హర మహాదేవ. కళ్యాణదాతలందరూ కూడా స్వామివారికి కంకణధారణ యజ్ఞోపవేధారణ జరుగుతుంది. అందరూ నమస్కారం చేసుకోండి. ఓం విశ్వేత్తాదేశవరేణ పరావనత్పరసమ్మతమస్వభావన శిరవాయుబంధవే స్వామిం దక్షిణకంకణమధ్యాత్ కంకణధారమహోతమహోతస్తదేవ్యः చమ్య యజ్ఞోపవేతం రబొమ్మవేతం ప్రజాపతి. महोत्सवं दध्यादो तन्महे मल्लिकार्जुनस्वामिपाद्यं सपाद्यं नमो ब्रह्मण्यदेवो ब्राह्मणिताजागाध्याय नमः शम्भवे नमः शङ्कराज नमः मये महोमेशवेद्यम् एवं मुस्त्राडभेवसावसादिक्षिद्रामं। भौजस्वभेदमक्रवीरन्द्रस्त्वमेरपञ्चदधेरमध्यमिदमातेन सकलेन रक्ष देवीं मामगणगणं बध्यात् समङ्गलीरमधुर्भागं धमे तपश्चदा सौभाग्यमश्वेदत्ताधात्तमपरेधना भक्तिलकल्याण। तदाग्रवधार्वर्योर्मध्ये प्रत्यन्नपटं मध्वा सकलैकदानन्दकारणाय कन्यादानकाले आदौ महासङ्कल्पमन्त्रपटं करिष्ये। ॐ अस्य श्रीमदादिवस्य भगवतः सच्चिदानन्दविग्रहस्य परब्रह्मणः सकलजगत्पादानभूतविराटरूपाधिष्ठतत्त्वलक्षप्रपञ्चभाष्याभ्यन्तरप्रपूर्णस्य नित्यानन्दकं नलधैशैलघ्राकिंहासनमध्यमध्यासनस्य राजधानयः श्रेणमुख्यतमे कनकरजतवज्रवैढूर्यगोमेधिकपट्टरागमरगतमाणिक्यस्फटिकादिम्यघरैब्रह्मते श्रीवेङ्कटाचलहेमकोटरहिरामनेश्वरातीर्थराजाभृते त्रिपुरान्तकसिद्धवटालं मुनिमामाहेश्वराख्यदिव्यचतुर्द्वारोपशोभिते एलेस्करस्कन्दसोमेश्वरपशूनाचलसङ्गमेश्वराध्यपद्वारोपशोभिते चतुर्द्वारवृषभखेचरसिद्धगतमन्विते भस्वधनेन्धनपाषाणबालकादिव्यज्योतिप्रकाशिते शिलाधारस्वरूपशिवलिङ्गदेवताङ्किते त्रिपुराप्रवराष्टमहायोगिन्यादयोगपीठसदाक्षाणे प्रमुखे कदले पुनराजिते पुरुहूतार्मयातधानवर्णवायुकुबेरेशानाद्यष्टलाकबालकबालिते सकलसुरासुरकिन्नरकिम्बुरुढकर्णकन्दनाध्यासिते त्रिंशज्योतिर्मिश्रेणस्य श्रीशैलसुतप्रदेशे श्रीमन्मल्लिकार्जुनभ्रमराम्बाधिपुरान्तकरेलकण्ठदिव्यकुलिङ्गसन्निधौ ब्रह्मविष्णुद्राख्य श्रीगिरित्रयमध्ये दक्षिणावृतकौलयाकारकूर्मपीठपर्यन्तम् अस्याः पाताळङ्गायाः पूर्ववाण्या पश्चिमकूले षट्कोणमध्ये शृङ्गतीर्थचक्रतीर्थनारसंहतीर्थसरस्वते भोगवते नमति सङ्गमे कूर्माधिष्ठिताधारशक्तं देशेषात्मकलपरदाष्टकयो प्रतिष्ठितस्य कमठकर्कटपाठेन नवमुण्डोगतिमतिमङ्गलादिघोरजलचलसङ्गसम्भ्रमकल्लोलमल्लिकास्थापित महापेसङ्गमुक्ताभ्रनाराधिविराजिते वेलाञ्जलजलनमेखलावलि सर्वधर्मं सर्वपर्वसार्वभौमस्य करशिलात्रिपुत्रप्रथमामृतपो महात्मेन सोममृततपविशेषेण चन्द्रगुप्तनिर्मम सम्भ्रमचन्द्रपदे कन्यापुष्पप्रधानेन च युगयुगसहस्रेषु ब्रह्मविष्णुद्रादित्रयत्रिंशत्कोटिपदा सा निजे विराजिते शिखरे स्वरहाटके स्वगुणघण्टाउद्देश्वरघण्टिकाउद्देश्वर एकरात्रसिद्धेश्वर जलसिद्धेश्वर सालङ्गद्धेश्वर कन्नरेश्वर पापनाशेश्वर इष्टकामेश्वर कोटिशङ्करेश्वर कोटिलिङ्गाधीनां सरस्वती भोगवती मनोहरगङ्गाधीनां मल्लिकागुण मनोहरगुण सूर्यगुण चन्द्रगुण शङ्खगुण चक्रगुण लावगुण प्रियागुण ब्रह्मगुण विष्णुगुण रुद्रविभूतगुणादि मुख्यगुणादीनां रुद्रपादमित्रपदगुणाक्षमृतवेदपाताळङ्गान्तरसलिलालिङ्गतोभयकूलालङ्गतर्वाटिका भोरमध्ये स्वरगरुडोरकिन्नरकं प्रबन्धमधुरगीत विश्रुतवनबिल्ववन शृङ्गारवनकदलेवन करवेनमन कन्यकारवनादि बहुदिव्यवनानां भृगरार्धादिस्ताराणाम् उदयताल नक्षत्रताल चन्द्रताल सूर्यताल श्रीशैलशकलशाखादीनाम् अदृश्य दृश्यावश्यतमगानमगाय प्रवेश अयस्तम्भ अग्निस्तम्भ जलस्तम्भ खड्गस्तम्भाञ्जनादिव्यौषधीनां। साधकनता प्रच्छन्न विशल्यगण सौवर्ण्यगण सन्धानक सञ्जीवगणादिव्यमूलिकाधीना नारसिंहबलनाडिका बलचण्डिका बलचैडिका बलपन्नकबल भैरव बल वृषभ बल खेच बल पाताळबलादि समस्तबलाधीना कल्पतरकामधेन चन्दामणे स्पर्शवेदेहे मानदातनाकाष्ठज्योतिषसिद्धरसाधीनां शतकोटिशिवलिङ्ग अष्टकोट्याकाशलिङ्ग कोटिस्वयंभूलिङ्गादीनां अर्धनारे भ्रमरा परमेश्वरे मुख्यत्रिकोटिमहाशक्तिस्थानानां अरुणोदय तपनोदय सङ्गमाध्यात्मिक सायङ्काल अर्धरा षट्कासु पूजाबलाधीनां शाकाहार बलाहार कुच्छ्रो भवास वर्षो भवास हैनो भवास मासो भवास वक्षो भवास बलाधीनां नन्देश्वरचण्डेश्वरभङ्गेश्वर वीरभद्रेश्वर अष्टदिक्पालक श्रीगिरेश्वरनिधाने श्रीमत्पर्वतपूर्वद्वारा त्रिपुरान्तकदर्शनद्वारा ज्योतिषसिद्धवट प्रत्ययद्वारा लम्बरे बालमहेश्वर उत्तरद्वारो मामहेश्वर चतुर्द्वारोपद्वाराणां निषद हेमगुणविन्ध्याचलानां दक्षदिग्भागे मलयाचलश्च उत्तरदिग्भागे ब्रह्मगिरि विष्णुगिरि रुद्रगिरिगिरित्रये मध्ये दक्षिणावृतगोपलयाकारमण्डक्षेत्रे श्रीशैलमहाक्षेत्रे कल्याणमण्डपेङ्गा ब्रह्मराम्बासवेदमल्लिकार्जुनस्वामिसन्निधौ अस्मिन् वर्तमानव्यवहारचान्द्रमाण श्रीक्रोधनामसमुद्रे दक्षिणाणे हृतो कार्तीकमासे कृष्णपक्षे षष्ट्यां वासरे बृहस्पतिवासरे शुभनक्षत्रे शुभयोगे शुभकरणे వంగనమీష్టాయాం శుభతతో యజమానస్య అందరూ అస్మాకం అనుకోండి సహకుటుంబానాం సపుత్రే భవద్బాంధవనాం సపర్వాణాం క్షేమస్థైర్య ధైర్య విజయభయైరಣ್యేశ్వర్యావిత్యర్థం ధర్మార్థకామ్యమోక్షచతుర్విధఫలవృషాచంద్రస్య యజమానస్య దశపూర్వేషాం దశాపరేషాం సర్వేషాం మిత్రునానకావితీర్య శాశ్వత సదాశివవాచ్యర్థం తిలైः సూర్యమండలపర్యంతం రుద్రాశేర్వర్ణహస్రావసానే ఏకైకతిలాపకరణక్రమేణ సర్వరాశ్చవర్ణకాలే సదాశివవాచ్యర్థం యవైశ్చంద్రమండలపర్యంతం రుద్రాశేర్వర్ణహస్రావసానే ఏకైకైవాపకరణక్రమేణ సర్వరాశ్చవర్ణకాలే సదాశివవాచ్యర్థం మాషైర్ధ్రువమండలపర్యంతం రుద్రాశేర్వర్ణహస్రావసానే ఏకైకమాషాపకరణక్రమేణ సర్వరాశ్చపకరణకాలే సదాశివమాచ్యర్థం శివస్య సాలోక్య సామీప్యధర్మాజ్ఞప్రాప్యర్థం కారణాగమోక్తప్రకారణచోత్తమాన్ సహిరణ్యోతిసాలంకృతకన్యాదానమహం ఓం కన్యాం కనకసంపన్నాకనకాభరణైర్యుతాం దాస్యామి సంభవేద్భ్యం శివలోకజిగేషయ కన్యేమాకృతో భూయాత్ కన్యమే దేవార్శయోః కన్యమే సర్వతో భూయాత్ స్వద్వానాం మోక్షమాప్నుయాత్ ఈశ్వంబర సర్వభూత సాక్షిణ సర్వదేవత భ్రమరాంబాం ముదాస్యాం భక్తానాం దారుణాయ why భ్రమరాంబాం సాలకుదాం సాధ్యేం సుశీలాం మతే ప్రేతోహం ప్రేచ్ఛామి సర్వకామార్థసిద్ధయే ఓం చతుస్సాగ్రబ్రాహ్మణే భువం భవతు పరార్ణ్యతాకాశప్రభావిగోత్రోద్భవస్య త్రికూటపర్వతాయ వర్మణో నప్త్రే చతుస్సాగ్రబ్రాహ్మణే భువం భవతు పరార్ణ్యతాకాశప్రభావిగోత్రోద్భవస్య గంధమాసనపర్వతాయ వర్మణ పౌత్రే చతుస్సాగరబ్రాహ్మణే భువం భవతు పరార్ణ్యతాకాశప్రభావిగోత్రోద్భవస్య హిమవత్పర్వతాయ వర్మణ పుత్రే చతుస్సాగరబ్రాహ్మణే భువం భవతు పరార్ణ్యతాకాశప్రభావిగోత్రోద్భవే అఖిలభువనాధీశ్వరీం భ్రమరాంబానాం హ్రీం కన్యాం ఓం చతుస్సాగరబ్రాహ్మణే భువం భవతు నిరావణపరార్ణబలిహోత్రోద్భవస్య శివశర్మణానప్త్రే చతుస్సాగరబ్రాహ్మణే భువం భవతు నిరావణపరార్ణబలిహోత్రోద్భవస్య సదాశివశర్మణ పౌత్రాయ చతుస్సాగరబ్రాహ్మణే భువం భవతు నిరావణపరార్ణబలిహోత్రోద్భవస్య మాహేశ్వరశర్మణ పుత్రాయ చతుస్సాగరబ్రాహ్మణే భువం భవతు నిరావణపరార్ణబలిహోత్రోద్భవస్య గోత్రోద్భవాయ అఖిలభువనాధీశ్వరాయ శ్రీశ్రీశైలక్షేత్రమాసాయ శ్రీమన్మల్లికార్జునస్వామి వరాయ తుభ్యం ప్రజా సహాత్మంగర్మభ్య ప్రతిపాదయామి స్వస్తి. ఓం దేవస్యత్వాచ ప్రసవే సునార్భాభ్యాం భూష్ణస్తాభ్యాం గృహ్ణామి రాజా త్వా వరుణో నయతిష్ఠిరణ్యం they నామ తత్మస్య వయోధాత్రే మయో మహ్యమస్త ప్రతిగృహీతేకైతంగస్మాద కామః కామాయ కామో దాత కామ ప్రతిగృహీత కామకం సముద్రమాసా కామేన త్వా ప్రతిగృహ్ణామి కామై దత్తే ఏషా తే కామదక్షిణ స్థారస్వాంగరథ ప్రతిగృహ్ణాతు సోమాయ వాసారుద్రాయ. ध्रुवन्दे राजावणा ध्रुवन्दे बृहस्पतिः ध्रुवन्देन्द्रश्चाग्निश्चाष्टं धारयतां ध्रुवं ध्रुवाज्योर्ध्रुवा पृथिवे ध्रुवं विश्वमिदं पर्वता इमे ध्रुवो राजा विशामे वेदमाविष्टाः पर्वतिवाब्जाचरिन्दवस्तिराष्ट्रपदारय अवितिष्ठविधन्यदाधरे सुनेत्रवः इन्द्रपुत्रः त्रिटपक्षेत्राणुसञ्जयन् इन्द्रेण महीधरतो ध्रुवं ध्रुवेणमिषा तस्मै देवाधिब्रह्मण्य ब्रह्मणस्पतिः नमः पार्वतीपदे हर हर महादेव। पार्वतीपदे हर हर महादेव। ॐ श्रीमन्माधकदन्तवासवरतमस्तैश्चतुर्भियत भक्तानामखिलेष्टकार्यबलदश्रीसिद्धिविघ्नेश्वरः शुद्धमृपप्रसन्नवदनकृष्टाञ्जनालङ्कृत गौरी गर्भसमद्भवत्स भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान भूतेश परमेश्वर पशुपतिर्भूतिप्रेयशङ्करः करुणे गणधिकलाधिकलां होळिक्नाम्बोरधिः वामाङ्गे हिमोद्ग्रे सुहृदा गङ्गाकपर्देश्वरः कल्याणोत्सवतत्परस्य भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान ईशार्धाङ्गनिवासिने पशुपतेरानन्दसंवर्धने कल्याणे गिरिनायकप्रेषुता गौरी भवाने शिव श्रीपञ्चाक्षरमन्त्रवाणिनृतकात्यायने पावने शैवानन्दमयाकृतस्थ भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान श्रीमज्जन्महामनेश्वरदामन्दाकिने पावने गौरीवल्लभमस्तकोद्भवजटाजूटान्तरङ्गस्थिता पुण्यात्मा भयावहत्रपदगा भागीरथे गौतमे सा गङ्गा परमादरेण भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान श्रीकण्ठाननेत्रसम्भवसत्कोपप्रदाभवद्भवः स्वरस्तामिशदक्षेऽन्यवयेरिञ्चदक्षं धरान् शौर्येणामृतदिव्यस्रवयः श्रीवीरभद्रेश्वरः कल्याणोत्सवतत्परस्य भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान सेनानिस्रभूजिताङ्घ्रैगणः श्रीकार्तियाह्वयः स्वरस्तामिशदानवाಳ್मन्नाद्येन प्रतापो महान् श्रीगौरी हृदयानां भजलकारानन्दसंवर्धितः स्कन्दसुन्दरषण्मुखस्थ भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान रत्नालङ्कृतहेमविद्युत्कल्याणसन्धायिने श्रीधामधरदाचिराजतोपर्नन्देशनन्देश्वरः वीणावाद्यविशारदः पशुपतिर्गम्भीरकण्ठस्वनः कल्याणोत्सवतत्परः स भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान किञ्चित् किञ्चित् वामपादरचनां मञ्जीरमञ्जीरणां चञ्चत्काञ्चितकङ्कणे जनः द्रावारसम्पत्करं काञ्चीताण्डवखण्डनोज्युतकुटदण्डोज्ज्वलं कुण्डलं चण्डीरक्षचण्डिका पुरपुरः ताण्डवं कल्याणोत्सवतत्परः भवतां कुर्यात् सदा मङ्गलं। सावधानादमुहूर्ते सावधानादुलग्ने सावधान सुस्तिष्ठासीतसहस्राणां द्विगुरुदेवत्यानां पाकशासनयमनियमासनप्राणायामप्रत्याहारध्यानधानसमासोऽन्यकाष्टाङ्गयगुरुदयेः वसिष्ठबालखिले विश्वामृतदक्षकात्यानकौण्डिन्यगौतमाङ्गिरस पाराशरजव्यासवाल्मीकसुखसवनकभारद्वाज सनकसनन्दनसनकुमारसनच्छुयात कपिलदधीच सानन्दनाथाय मुख्यमुनीनां ब्राह्मणश्चतुर्मुखानां परमेश्वरश्च पञ्चमुखानां कुमारस्वामिनां षण्मुखानां सप्तद्वीपानाम् अष्टवसूनां नवब्रह्मणानां दशयोगेश्वराणाम् एकादशरुद्राणां द्वादशादित्यानां त्रयोदशमुनीनां चतुर्दशभुवनानां पञ्चादशाधिपानां षोडशकलानां श्रीनन्दनाथाट्यवीर्गविरुद्राट्टरुण्डावणतद्रुकरेण गोकर्ण गजकर्ण जयकर्ण जितकर्ण शूलकर्ण घण्टागणादिष्टाशप्रमथगणानां ज्योतिःशास्त्रे काण्मांसद्वादशां चत्रिंशां चतुर्विंशकानां निरन्तरमनुकूलास्वस्त्रवे ग्रहाः शुभनक्षत्राः शुभैकादस्थानबलदावृतासु मुहूर्तासु प्रसन्ना भवन्त। जय नमः పార్వతీపతయ హర హర మహాదేవ. కళ్యాణదాతలు 50 మంది భక్తులకు తెలియజేయడమేమనగా స్వామివార్లు మనందరూ కూడా కళ్యాణమూర్తులుగా దర్శనమిస్తున్నారు కాబట్టి సమయం पादयोपाद्यमुपयामि हस्तयोः अर्घ्यमुपयामुखे आचमुपयोचारस्नानम् ओम भूष्टामहे भूस्थान उच्चिदातनामहेनाञ्चक्षते योवस्य वाजेतेनः विशतेरो मातरः तस्मा अरङ्गमावयश्चक्षयो ह्यजन्मधापोः जनयदाजनः शुद्धोदकस्नानोपायामि स्नानान्तौ शुद्धाचमनीयं समर्पयामि अभिवस्त्रार्थमक्षतारोपयामि यज्ञोविदार्थोलग्नार्थमक्षतानुपुष्पैः पूजयामि। ॐ भवस्य देवसपत्यनमः सर्वस्य देवसपत्यः देवसपत्यमा रुद्रस्य देवसपत्यमा उग्रस्य देवसमं भीमस्य देवसपत्यनमहतो देवसपत्ये नमः। नानाविधपरमपुष्पाणोपयामि धूपमाग्रापयामि धीपं धूपदीपार्णौ शुद्धा अचमनोपयामि। ॐ ओर्भवस्व ॐ दत्सवितर्वरेणं भर्गो देवसिन्धियायानं प्रचोदयात् अर्धं वा सच्चेरपरिषिण्यामृतवसमृतोऽवस्थामध्ये माङ्गल्यदेवतां चित्रान् निवेदयामि। ॐ मनाय स्वाहा ॐ मनाय स्वाहा ॐ यनाय स्वाहा ॐ मनाय स्वाहा ॐ समनाय स्वाहा। मध्ये मध्ये पानुपयामि उत्तरापनुहस्तौ वृक्षायां पादौ वृक्षायां शुद्धा आचमुपयातां मुपयामि हिराजनमं हिरण्यपात्रमधो पूर्णं दाति मधव्यो शारदे कथा ब्रह्मणो वरदे कथे यजमानायस्तेजो दाति कर्पूरारनिराजनं दर्शयामि नीराजनां शुद्धा आचमुपया नमः पार्वतीपतये हर हर महादेव। कल्याणं वैभोगं। श्रीभ्रमरवधुवै नमुच्यत। పెళ్లి పీటలనెక్కి మురిపించా కళ్యాణ తిలకం ధరించా పెళ్లి పీటలనెక్కి మురిపించా మంగళధ్వనులతో వరమాలలనిడ ముగ్ధ మనోహరులై అలరించిరి श्रीभ्रमरवधुवै नमुच्यत। మంగళకరుడు తలయొగ్గి తరించి మంగళకరుడు మాంగళ్యధారణ చేయ సర్వమంగళ తలయొగ్గి తరించి పసిడి తలంబ్రాలు నొసగి క్రీడింప జనులెల్ల తిలకించి వర్ధిల్లను శ్రీశైలగిరియందు విరాజిల్లిరి మహాదేవుడే వరుడు మల్లన్న ఇచ్చట మహానిత్య శ్రీభ్రమరవధువై నముచ్చట।